नमो नमः। मम नाम वीर सनातन पुराणेन्दुरायः, नागार्जुन उमेश संस्कृत महाविद्यालयस्य प्राध्यापकः साहित्यविषयस्य। अद्य यः विषयम् अस्ति उपशास्त्री कक्षायाः कृते पाठः साहित्ये अस्ति किरातार्जुनीयम्। किरातार्जुनीयं काव्य महाकवि भारवी विरचिता। तस्य उपरि अद्य वर्गः अस्ति। उपशास्त्री मध्ये अस्ति प्रथम सर्गस्य 1तः 21 श्लोकाः यः पाठनीयम् अस्ति। तर्हि अद्य अहं विभागं कृत्वा एव वर्गं नेतुं शक्नोमि। कारणमस्ति अस्ति किमस्ति घटनाक्रमः। प्रथम सर्गस्य किं घटनाक्रमः अस्ति तस्य चर्चां कर्तुं शक्नोमि। और तथापि वस्तुनिष्ठ प्रश्नोत्तराणि सन्ति, तस्य अपि अहम् एकाएकी कर्तुं शक्नोमि। तत्पश्चात् यः अस्ति किरातार्जुनीयस्य किमस्ति भावः, किमस्ति ग्रन्थपरिचयः, किमस्ति कविपरिचयः, तत्र उपरि इदानीमहं भवन्तां सह वार्तां कर्तुम् इच्छामि। किमस्ति किरातार्जुनीयं। किरात वनेचरः, तस्य अर्जुनस्य सह संवादः अस्ति। प्रथमः यः सर्गः अस्ति तत्र किमस्ति घटनाक्रमः। स्थानमिति द्वैतवनं। तत्र किमस्ति युधिष्ठिरः अर्जुनः भीम नकुलः सहदेवः द्रौपदी सह वार्तां करोति। इतोपि युधिष्ठिरः मनसि यः विचारः आगतवान्, किमर्थं न दुर्योधनस्य इदानीं शासनव्यवस्था किम् अस्ति, कथं चालयति शासनं व्यवस्था, कथं चालयति हस्तिनापुरस्य राजव्यवस्था, तस्य निमित्तम् एकः वनेचरः यः वने चरति इति वनेचरः ताम् अधिकृत्य तां नियुक्त्य तां प्रेषितवान्। कुत्र प्रेषितवान्? हस्तिनापुरे प्रेषितवान्। तर्हि किम् अभवत् कि वनेचरः दुर्योधनस्य शासनव्यवस्था वृत्तिं नेतुं ब्रह्मचारी रूपेण गत्वा सम्पूर्णवृत्तान्तम् आगत्य महाराज युधिष्ठिरं पार्श्वे कथावृत्तान्तम् उक्तवान्। हे महाराज, इदानीं दुर्योधनः सुचारुरूपेण समीचीनं शासनं करोति स्म। द्यूतक्रीडायाः कपटेन विजितुं यः प्रदेशः अस्ति नीतिनियमानुसारेण प्रजानां वशीभूतं कर्तुम् इच्छति। सर्वासां सह समीचीनं व्यवहारः करोति स्म, ध्यानपूर्वकं करोति स्म। सामदामदण्डभेदस्य समुचितं स्थानोपरि प्रयोगं करोति स्म। दुर्योधनः स्वकीय राज्ये सिंचनं व्यवस्था कृषिकार्ये हेतु सिंचनं व्यवस्था या अस्ति तस्य उपरि दुर्योधनः सम्यक् रूपेण कार्यं कृतम् अस्ति। इदानीम् अस्ति लोकतन्त्रे कथं भवतां प्रधानमन्त्रीं कार्यं करोति, तया तेन प्रकारेण एव दुर्योधनः सुयोधनः महाकवि भारवी उक्तवान् सम्यक् रूपेण शासनं प्रशासनं चाल्यते स्म। कृषकः वर्षोपरि केवलम् आश्रितम् आसीत् कतै वर्षोपरि मेघोपरि, परन्तु इदानीं दुर्योधनस्य कारणेन सम्यक् कृषकाः सम्यक् कृषिकार्यं कर्तुं शक्नोति। केवलं वर्षोपरि इदानीं सिंचनव्यवस्था राजव्यवस्था बहु सम्यक् जाता। तेन कारणेन कृषकः वर्षोपरि केवलम् आश्रितं न आसीत्। एतत् वनचरः उक्तवान्। नृपजनाः तस्य आदेशं हर्षेण स्वीकुर्वन्ति, समयेन भूमिकरं ददाति स्म। अनेन प्रकारेण स दिनानुदिनं समुन्नतं भवति स्म। वनचरः उक्तवान् दिनानुदिनं सम्यक् रूपेण यः कार्यमिदानीं करोति, परन्तु तथापि तस्य मनसि भवतः आतङ्कः स्थितम्। यानी कि भवतः मनसि, यानी कि वनेचरः उक्तवान् दुर्योधनस्य मने स्थिति आत्मे स्थिति भवतः सह भयम् अस्ति। भयेन सह इदानीं कम्पनम् अपि करोति, शासनं करोति, परन्तु तादृशमेव भयं स्थितम् अस्ति दुर्योधनस्य मनसि। समाचारं दत्त्वा भवान् अनेक प्रकार दुर्योधनस्य समाचारं ज्ञात्वा भवान् तस्यापि समुचित प्रतिकारं करणीयः। एतादृशं कथित्वा पुरस्कारं प्राप्य सः वनेचरः गतवान्। तत्पश्चात् युधिष्ठिरः सम्पूर्णवृत्तान्तं द्रौपदी समक्षं भ्रातृभिः उक्तवान्। यानी कि भाइयों के सामने और जो है द्रौपदी के सामने ऐसा बात रखा
क्योंकि जब वनवास की स्थिति में है तो दैत वन में युधिष्ठिर ने जो है सभी भाइयों से चर्चा करके अपनी शासन व्यवस्था हस्तिनापुर को जानने के लिए ऐसी व्यवस्था की, कहा वनेचर को भेजा जाए, और उस वनेचर को जो है ब्रह्मचारी के भेष में भेजे हैं। और वो वनेचर जो है जाता है और युधिष्ठिर किस प्रकार से जानकारी लेना चाहते हैं वैसी वो वनेचर जो है सत्य सत्य सारी घटनाओं को वो बताता है। बड़े ही मार्मिक और बड़े ही शब्द के अर्थ गंभीरता के साथ भारवे अर्थ गौरवम में किरातार्जुनीयम में जो प्रस्तुति है बहुत ही अद्भुत है। छात्रों, आज हम लोग किरातार्जुनीयम के एक जो है ग्रंथ परिचय सह लेखकस्य परिचय को भी हम लोग जानेंगे। किरातार्जुनीयम इत्यस्य ग्रंथस्य लेखकः कः अस्ति भारवी और शैव मतावलंबी प्रकान पंडितः और राजनीतिर महान ज्ञाता कः अस्ति भो तस्ति कः अस्ति भो छात्र कः अस्ति यानी भारवी ही महोदय भारवी कवि भारवी अस्ति दक्षिणात् ब्राह्मण आसीत् वीर रस श्रवण रस वर्णन कुशलः अलंकृतः शैल्यः प्रवर्तकः आसीत्। कालिदासः यथा कालिदासस्य यश कीर्ति बहु सम्यक् अस्ति तथापि एकः ग्रन्थ एव अस्ति भारवीः, परन्तु किरातार्जुनीयस्य कते भारवे अर्थ गौरवम् एतत् महत्तम इदानीम् अस्ति। कस्य काव्ये अस्ति? किरातार्जुनीयं काव्ये अस्ति। कुशील गोत्रीय ब्राह्मणाः आनन्दपुरे निवसन्ति स्म। कुशीलयः गोत्रः ब्राह्मणः आनन्दपुरे निवसन्ति स्म। इदानीं किमभवत्? अस्मिन्नेव वंशे नारायण शास्त्री आसीत्। इन्हीं के वंश में नारायण स्वामी थे। तस्य पुत्रः दामोदरः, उसके पुत्र दामोदर भारवी आसीत्। दामोदरस्य नामेव भारवी आसीत्। भारवी दण्डिनः प्रपितामह आसीत्। दण्डी के प्रपितामह थे इनके आसीत्। तस्य काल स्थितिः 600 ईस्वीय समीपम मन्यते। संस्कृत विद्वत् समाजे भारवे अर्थ गौरवम नारिकेल फल सम्मितम बचो। नारिकेल फल यथा पश्यतु, नारिकेल नारियल वो आपने खाया होगा। नारिकेलम फलम पश्यतु कति काठिन्यम अस्ति, वो शक्त टूटता नहीं। तादृशमेव भारवे कविः अस्ति, तस्य अर्थः एव बहु क्लिष्टः अस्ति, परन्तु तस्य आनन्दः तस्य अर्थानन्दः पश्यतु।